अस्य श्रीदुर्गास्तोत्रमहामन्त्रस्य बदरीनारायणी ऋषिः अनुश्चन्दः श्रीदुर्गाभ्या योगदेवी देवता मम सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः दुर्गायै नमः नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कालिकापाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोस्तु ते चण्डे नमस्तुभ्यं तारिणी वरवर्णिनी काचायनी महाभागे विजये जये सिखिपिञ्चध्वजधरे नानाभरणभूषिते अट्टशूलप्रहारणे खड्गकेटकधारिणी गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषास्प्रक्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये उमेशा श्वेते कृष्णे कैटभनासिनी हिरण्याक्षिभिरूपाक्षी सधूम्राक्षि नमोऽस्तु ते वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसी जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वम् ब्रह्मविद्या विद्यानाम् महानिद्रा च देहिनां स्कन्दमाता भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकृष्टा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान् त्वं जम्भनी मोहिनी च मायाहि श्रीस्थदैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिः द्रुतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्ष्यसे सिद्धचारणैः स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवत्मे मे नित्यं त्वत्प्रासादद्रणाजिरे त्वत्प्रासादद्रणा अस्य श्रीदुर्गास्तोत्रमहामन्त्रस्य बदरीनारायणी ऋषिः अनुश्चन्दः श्रीदुर्गाभ्या योगदेवी देवता मम सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः ॐ ह्रीं दुर्गायै नमः नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कालिकापाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोस्तु चण्डे नमस्तुभ्यं तारिणी वरवर्णिनी काचायनी महाभागे विजये जये सिखिपिञ्चध्वजधरे नानाभरणभूषिते अट्टशूलप्रहारणे खड्गकेटकधारिणी गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषास्प्रक्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये उमेशा कम्भरी कृष्णे कैटभनासिनी विरूपाक्षि सधूम्राक्षि नमोऽस्तु ते वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसी जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वम् ब्रह्मविद्या विद्यानाम् महानिद्रा च देहिनां स्कन्दमातार्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकृष्टा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान् त्वं जम्भनी मोहिनी च माया हि श्रीस्थदैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिः द्रुतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्ष्यसे सिद्धचारणैः स्तुतासि महादेवी महादेवी विशुद्धेनान्तरात्मना जयो भवत्मे मे नित्यं त्वत्प्रासादद्रणाजिरे त्वत्प्रासादद्रणा अस्य श्रीदुर्गास्तोत्रमहामन्त्रस्य बदरीनारायणी ऋषिः अनुश्चन्दः श्रीदुर्गाभ्या योगदेवी देवता मम सर्वाभीष्टसिद्ध्यर्थे दे जपे विनियोगः ॐ श्री दुर्गायै नमः नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कालिकापाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोस्तु चण्डिचण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायिनी महाभागे विजये जये सिखिपिञ्चध्वजधरे नानाभरणभूषिते अट्टशूलप्रहारणे खड्गकेटकधारिणी गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषास्प्रक्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये उमेशा कम्भरी कृष्णे कैटभनासिनी हिरण्याक्षिभिरूपाक्षी सधूम्राक्षि नमोऽस्तु ते वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसी जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं विद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातार्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकृष्टा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान् त्वं जम्भनी मोहिनी च माया हि श्रीस्थदैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिः द्रुतिर्दीप्तिश्चन्द्रादिच्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्ष्यसे सिद्धचारणैः स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवत्मे मे नित्यं त्वत्प्रासादद्रणाजिरे त्वत्प्रासादद्रणाजिरे अस्य श्रीदुर्गास्तोत्रमहामन्त्रस्य बदरीनारायणी ऋषिः अनुश्चप्ः श्रीदुर्गाभ्या योगदेवी देवता मम सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः दुर्गायै नमः नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कालिकापाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमस्तुते चण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायिनी महाभागे विजये जये सिखिपिञ्चद्वजधरे नानाभरणभूषिते अर्तशूलप्रहारणे खड्गकेटकधारिणी गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषास्प्रक्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये उमेशा कम्भरी कृष्णे कैटभनासिनी हिरण्याक्षिविरूपाक्षी सधूम्राक्षि नमोऽस्तु ते वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसी जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्याविद्यानां महानिद्रा च देहिनां स्कन्दमातार्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकृष्टा सरस्वती सावित्री वेदमाता च तथा वेदान्त कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान् त्वं जम्भनी मोहिनी च मायाहि श्रीस्थदैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिः द्रुतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्ष्यसे सिद्धचारणैः स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवत्मे मे नित्यं त्वत्प्रासादद्रणाजिरे त्वत्प्रासादद्रणाजिरे अस्य श्रीदुर्गास्तोत्रमहामन्त्रस्य बदरीनारायणी ऋषिः अनुश्चन्दः श्रीदुर्गाभ्या योगदेवी देवता मम सर्वाभीष्टसिद्ध्यर्थे दे जपे विनियोगः ॐ ह्रीं दुर्गायै नमः नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कालिकापाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोस्तु चण्डिचण्डे नमस्तुभ्यं तारिणी वरवर्णिनी काच्यायिनी महाभागे विजये जये सिखिपिञ्चद्वजधरे नानाभरणभूषिते अर्तशूलप्रहारणे खड्गकेटकधारिणी गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषास्प्रक्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये उमेशा कृष्णे कैटभनासिनी। विरूपाक्षि सधूम्राक्षि नमोऽस्तु ते वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसी जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्याविद्यानां महानिद्रा च देहिनां स्कन्दमातार्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकृष्टा सरस्वती सावित्री वेदमाता च तथा वेदान्त कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान् त्वं जम्भनी मोहिनी च मायाहि श्रीस्थदैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिः द्रुतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्ष्यसे सिद्धचारणैः स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवति मे नित्यं त्वत्प्रासादद्रणाजिरे त्वत्प्रासादद्रणाजिरे